सर्वेभ्यो नमस्कारः। श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणे नमोऽस्तु ते। 35तमः श्लोकः। मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमापस्त्वं भूमिस्त्वयि परिणतायां न हि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभृषे। पदच्छेदः। मनः त्वं व्योम त्वं मरुत् असि मरुत्सारथिः असि त्वम् आपः त्वं भूमिः त्वयि परिणतायां न हि परं त्वम् एव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभृषे। अन्वयः। हे भगवति, मनः त्वं व्योम त्वं मरुत् असि मरुत्सारथिः असि त्वम् आपः त्वं भूमिः त्वयि परिणतायां परं न हि त्वमेव स्वात्मानं विश्ववपुषा परिणमयितुं शिवयुवति भावेन चिदानन्दाकारं बिभृषे। इदानीं सर्वात्मकत्वेन स्तौति। भगवतीं जगदात्मकत्वेन वर्णयति। हे भगवति, मनः त्वम् आज्ञाचक्रस्थितं मनस्तत्त्वं त्वम् एव। मनः त्वदभिन्नं। नवमे श्लोके तत्त्वानां स्थानानि वयं ज्ञातवन्तः। पुनः स्मरामः। महीं मूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सह रहसि पत्या विहरसे इति। आज्ञाचक्रस्थितं मनः त्वम् एव। व्योम त्वम् आकाशतत्त्वं विशुद्धिचक्रान्तस्थितम् आकाशतत्त्वं त्वम् एव। आकाशमुपरि इति नवमे श्लोके। मरुत् असि मरुत् त्वमसि। मरुत् पवनः वायुः। वायुतत्त्वम् अनाहतनामकसंवित् चक्रान्तर्गतं वायुतत्त्वं त्वमसि। हृदि मरुतम् इति नवमे श्लोके। मरुत् सारथिः असि। मरुत् वायुः, सारथिः सहायः, यस्य सः। सः कः? वह्निः, अग्निः। अग्नेः सहचरः वायुः, अतः वायुसखः इत्यपि नाम अग्नेः। स्वाधिष्ठानगतम् अग्नितत्त्वं त्वमसि। स्वाधिष्ठाने स्थितं हुतवहं त्वमसि। त्वम् आपः। आपः जलानि। मणिपूरान्तर्गतम् अप्तत्वं त्वम् असि। कमपि मणिपूरे इति नवमे श्लोके। त्वं भूमिः, पृथ्वी। भूमितत्त्वं मूलाधारान्तर्गतं भूमितत्त्वं त्वम् असि। एवं रूपेण त्वयि परिणतायां सत्यां भवत्यां परिणतायां परिणतिम् अथवा तादात्म्यं गतायां सत्यां विराट् रूपेण वृद्धिं प्राप्तायां रूपान्तरं प्राप्तायाम् अवस्थान्तरं प्राप्तायां सत्यां यदा त्वं विराट् रूपेण परिणता भवसि तदा न हि परं परं न हि इतः परं न किञ्चिदस्ति इत्यर्थः। त्वदतिरिक्तं वस्तु न किञ्चित्, सर्वं
त्वद्रूपमेव इत्यर्थः। सर्वं त्वमेव असि। त्वत्परिणामरूपमेव जगत् इत्यर्थः। त्वत्तः अन्यत् किमपि नास्ति, न हि परम्। त्वमेव स्वात्मानं, त्वमेव स्वस्वरूपं, स्वकीयम् आत्मानं विश्ववपुषा परिणमयितुं प्रपञ्चस्वरूपेण विश्ववपुषा जगदाकारेण विश्वाख्य जीववपुषा परिणमयितुं सृष्टिकाले व्यापकेन पूर्णेन रूपेण जगद्रूपतां प्रापयितुं चिदानन्दाकारेण चिच्छक्तेः आनन्दभैरवस्य च आकारेण परिणमयितुं प्रकल्पयितुं परिणामं कारयितुं शिवयुवतिभावेन, शिवयुवतिः हरमहिषिः, शिवस्य युवतिः जाया, तस्याः भावः तत्त्वं तेन शिवयुवतिभावेन शिवपत्नीतत्त्वेन शिवयुवतिचित्तेन लीलाविशेषेण शिवशक्तितादात्म्येन इत्यर्थः। शिवशक्तिभावेन चिदानन्दाकारं ब्रह्मस्वरूपं शिवतत्त्वं बिभृषे। चिदानन्दाकारं बिभृषे। चिच्छक्तेः आनन्दभैरवस्य च आकारं बिभृषे। धारयसि। चिदानन्दरूपं ब्रह्मस्वरूपं शिवतत्त्वं बिभृषे। चित् शिवः आनन्दः शक्तिः। चिच्च असौ आनन्दश्च तस्य ब्रह्मणः शिवस्य आकारं स्वरूपं बिभृषे। निरतिशयसुखं तस्य आकारः तं बिभृषे। पुष्णासि, धत्से, धारयसि। चिदानन्दाकारं किमर्थं बिभृषे? स्वात्मानं विश्ववपुषा परिणमयितुं। शिवशक्तिस्वरूपं प्राप्य त्वं जगत् जनयसि। बिभृषे इत्यत्र मध्यमपुरुष एकवचनं रूपं डुभृञ् धारणपोषणयोः धातुः। प्रपञ्चाकारेण परिणमयितुं त्वं शिवपत्नीभावेन चिदानन्दरूपं धारयसि। हे भगवति, आज्ञाचक्रे सूक्ष्मरूपेण अवस्थितं मनस्तत्त्वं त्वमसि, तथा व्योम विशुद्धिचक्रस्थम् आकाशतत्त्वं त्वमेव असि। मरुत् अनाहतचक्रस्थं वायुतत्त्वं त्वमसि। मरुत्सारथिः स्वाधिष्ठानचक्रगतम् अग्नितत्त्वं त्वमसि। आपः मणिपूरस्थजलतत्त्वं च त्वमसि। त्वं भूमिः मूलाधारगतं भूतत्वं च त्वमसि। एवं रूपेण पञ्चभूतसूक्ष्मात्मककार्यकारणरूपेण त्वयि भवत्यां परिणतायां सत्याम् एवंविध रूपान्तरेण स्थितायां न हि परं त्वद्विना अन्यत् नास्ति खलु। पिण्डाण्ड ब्रह्माण्डयोः एकरूपेण सर्वत्र त्वमेव वर्तमानत्वात् इति भावः। त्वद्व्यतिरेकेण जगत् प्रपञ्चः नास्ति। त्वं कारणरूपेण अवस्थितासीति व्याख्याने। श्लोकं पठामः। मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि। त्वमापस्त्वं भूमिस्त्वयि परिणतायां न हि परम्। त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवतिभावेन बिभृषे। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ओं श्रीगुरुभ्यो नमः। हरिः ओं। धन्यवादः।